ओं श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमानय स्वाहा। ओं ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्यै ॐ नमः शिवाय। ओं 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 श्रीगुरुभ्यो नमः मुगिलिचल्ल वेणुगोपाल दत्तात्रेय नमः। ओं धन्वन्तरि स्वामिने नमः। धन्वन्तरि स्तोत्रम्। नमो नमो विश्वविभावनाय नमो नमो लोकसुखप्रदाय नमो नमो विश्वसृजेश्वराय नमो नमो मुक्तिवरप्रदाय नमो नमस्तेऽखिललोकपाय नमो नमस्तेऽखिलकामदाय नमो नमस्तेऽखिलकारणाय नमो नमस्तेऽखिलरक्षकाय नमो नमस्ते सकलात्रिहत्रे नमो नमस्ते विरुजः प्रकर्त्रे नमो नमस्तेऽखिलविश्वदत्रे नमो नमस्तेऽखिललोकभर्त्रे सृष्टं देवचराचरं जगदिदं ब्रह्मस्वरूपेण ते सर्वं तत्परिपाल्यते जगदिदं विष्णुस्वरूपेण ते विश्वं संह्रियते तदेव निखिलं रुद्रस्वरूपेण ते संसिच्यामृतशीकरैर्हरमहारिष्टं चिरञ्जीवय यो धन्वन्तरिसंज्ञया निगदितः क्षीराब्दितो निःसृतो हस्ताभ्यां जनजीवनाय कलशं पीयूषपूर्णं ददत् आयुर्वेदमरीरचज्जनरुजां रानाशाय सत्त्वं मुदां संसिच्यामृतशीकरैर्हरमहारिष्टं चिरञ्जीवय श्रीरूपं वरभूषणं वरधरं त्रैलोक्यसम्मोहनं कृत्वा पाययति स्म यः पुरसुरगणान् पीयूषमत्युत्तमं चक्रे दैत्यगणान् सुधाविरहितान् सम्मोह्य सत्त्वं मुदा सञ्चित्यामृतशीकरैर्हरमहारिष्टं चिरञ्जीवय चाक्षुषोधरि सम्प्लावा भूवेदपध्यसाकृते सिञ्चामृतकणैः चिरञ्जीवय जीवय पृष्ठमान्तरनिर्घोर्णा निद्राक्षघमटाकृते सिञ्चामृतकणैः चिरञ्जीवय जीवय धरोद्धारहिरण्याक्षघातक्रोडाकृते प्रभो सिञ्चामृतगणैः चिरञ्जीवय जीवय भक्तत्रासविनाशात्ता चण्डत्वनुहरे विभो सिञ्चामृतगणैः चिरञ्जीवय जीवय याच्छाच्छलबलित्रासमुक्तनिर्जरवामनां सिञ्चामृतगणैः चिरञ्जीवय जीवय क्षत्रियारण्यसञ्छेदकुठारकरणैकरैणुक सिञ्चामृतगणैः चिरञ्जीवय जीवय रक्षोराजपत्रराजप्रतापाब्धिशोषणासुगराघव सिञ्चामृतगणैः चिरञ्जीवय जीवय भूभरासुरसन्दोहकालाग्नेरुक्मिणीपते सिञ्चामृतगणैः चिरञ्जीवय जीवय वेदमार्गरतानर्घ विभ्रान्त्यै बुद्धरूपदृक् सिञ्चामृतगणैः चिरञ्जीवय जीवय कलिवर्णाश्रमा स्पष्टा धर्मज्ञै कल्किरूपभाक् सिञ्चामृतगणैः चिरञ्जीवय जीवय असाध्या कष्टसाध्या ये महारोगा भयङ्कराः छिन्दितानासु चक्रेण चिरञ्जीवय जीवय अल्पमृत्युं चापमृत्युं महोत्पातानुपद्रवान् भेन्दगताघातये चिरञ्जीवय जीवय अहं न जाने किमपि त्वदन्यत् तमाश्रयेनाधपदं भुजन्ते
पुरुषतजन्मनसीप्सितं ते स्वकर्मणा केन समीक्षमीयां त्वमेव तातो जननी त्वमेव नाथश्च त्वमेव बन्धुः विद्याहीनागारकुलं त्वमेव सर्वं मम देवदेव न मे पराधं प्रविलोकय प्रभो अपराधसिन्धोश्च दयानिधिस्त्वं तातेन दुष्टोऽपि सुतः सुरक्ष्यते दयालुता तेव तु सर्वदास्मान् अहह विस्मरनाथ नमां सदा करुणया निजया परिपूरितः भुवि भवान् यदि मे न हि रक्षकः कथमहो मम जीवनमत्र वै दह दह कृपया त्वं व्याधिजालं विशालं हर हर करवालं चाल्पमृत्योः करालं निजजनपरिपालं त्वां भजे भावयालं कुरु कुरु बहुकालं जीवितं मे सदालं क्लीं श्रीं नमो भगवते जनार्दनाय सकलदुरितानि नाशय क्षौमारोग्यं कुरु क्लीं दीर्घमायुर्देहि स्वाहा अस्य धारणतो जापदल्पमृत्युः प्रशाम्यति गर्भरक्षाकरं श्रीणां बालानां जीवनं परं सर्वे रोगा प्रशाम्यन्ति सर्वा बाधा प्रशाम्यति उदृष्टिजं भयं नश्येत् तथा प्रेतादिजं भयम् इति श्रीधन्वन्तरीस्तोत्रं सम्पूर्णम् धन्वन्तरी अष्टकम् अद्य करिष्ये नमः। आदित्यं प्रस्थितं विष्णुं शङ्खचक्रगदाधरं दैत्यारिं सुमनस्येद्यं वन्दे धन्वन्तरिं हरिं मग्नं तं क्षीरधिं देवैः वहन्तं मन्दरं गिरिम् आविर्भूतं सुधावल्ग्या वन्दे धन्वन्तरिं हरिं किरीटतुलसीमाला कौस्तुभादिविभूषितम् हस्यन्तं सस्मितं देवान् वन्दे धन्वन्तरिं हरिं पीयूषकलशीहस्तं विलसत्मरम् नानौषधीपरिगतं वन्दे धन्वन्तरिं हरिं पीयूषहरणोद्युक्तान् दैत्यान् निर्जित्य तत्क्षणात् गोपायमानममृतं वन्दे धन्वन्तरिं हरिं मोहिनीरूपमास्ताय मोहयित्वादितेः सुतान् आशयन्तं सुधां देवान् वन्दे धन्वन्तरिं हरिं मायया एव पक्षस्थं राहुं विज्ञाय तच्छिरः निकृत्तवन्तं चक्रेण वन्दे धन्वन्तरिं हरिम् आरोग्यं दीर्घमायुष्यं बलं तेजोधियं श्रियम् अभक्तेभ्योऽनुगृह्णन्तं वन्दे धन्वन्तरिं हरिं धन्वन्तरे इदं स्तोत्रं भक्त्या नित्यं पठन्ति ये अनारोग्यं न तेषां स्यात् सुखं जीवन्ति ते चिरम् इति श्रीधन्वन्तर्यष्टकं सम्पूर्णम्। अच्युतानन्तगोविन्दा नामोच्चारणभेषजात् नश्यन्ति सकलरोगा सत्यं सत्यं वदाम्यहं शरीरे जर्जरीभूते व्याधिग्रस्ते कळेबरे औषधं जाह्नवीतोऽयं वैद्यो नारायणो हरिः धन्वन्तरिं गरुत्मन्तं फणिराजं च कौस्तुभम् अश्वत्थं सिन्धुराजं च स्मरेत् औषधसेवने इति धन्वन्तरि अष्टकं सम्पूर्णम्। लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ओम शान्तिः शान्तिः शान्तिः। स्वस्ति।